Harihi Om Shri Gurubhyo Namaha. This Narayaniyam is recorded by separating each stanza word by word for easy learning and familiarizing. Please share your feedback in the comments. Kindly subscribe and share to others. Om Namo Bhagavate Vasudevaya. Om Namo Narayanaya. Sriman Narayaniyam Dashakam 44 Sloka 7. Snihyati yaha tava putre. Snihyati yaha tava putre. Snihyati yastava putre. Snihyati yastava putre. Snihyati yastava putre. Muhyati sa na mayikaihi. Muhyati sa na mayikaihi. Muhyati sa na mayikaihi. पुनः शोकैः पुनः शोकैः पुनः शोकैः पुनः शोकैः स्निह्यति यस्तव पुत्रे मुह्यति सनमायिकैः पुनः शोकैः स्निह्यति यस्तव पुत्रे मुह्यति सनमायिकैः पुनः शोकैः स्निह्यति यस्तव पुत्रे मुह्यति सन मायिकैः पुनः शोकैः द्रुह्यति यः द्रुह्यति यः द्रुह्यति यः स तु नश्येत् स तु नश्येत् स तु नश्येत् द्रुह्यति यः स तु नश्येत् द्रुह्यति यः स तु नश्येत् द्रुह्यति यः स तु नश्येत् इति अवदत् ते इति अवदत्ते इत्यवदक्ते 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 महत्त्वं ऋषिवर्यः महत्त्वं ऋषिवर्यः महत्त्वं ऋषिवर्यः महत्त्वं ऋषिवर्यः महत्त्वं ऋषिवर्यः द्रुह्यति यः स तु नश्येत् इत्यवदक्ते महत्त्वं ऋषिवर्यः द्रुह्यति यः स तु नश्येत् इत्यवदक्ते महत्त्वं ऋषिवर्यः द्रुह्यति यः स तु नश्येत् इत्यवदक्ते महत्त्वं ऋषिवर्यः स्निह्यति यस्तव पुत्रे मुह्यति सन मायिकैः पुनः शोकैः द्रुह्यति यः स तु नश्येत् इत्यवदक्ते महत्त्वं ऋषिवर्यः स्निह्यति यस्तव पुत्रे मुह्यति सन मायिकैः पुनः शोकैः द्रुह्यति यः स तु नश्येत् इत्यवदक्ते महत्त्वं ऋषिवर्यः स्निह्यति यस्तव पुत्रे मुह्यति सन मायिकैः पुनः शोकैः द्रुह्यति यः स तु नश्येत् इत्यवदक्ते महत्त्वं ऋषिवर्यः स्निह्यति यस्तव पुत्रे मुह्यति सनमायिकैः पुनः शोकैः द्रुह्यति यस्य तु नश्येत् इत्यवदक्ते महत्त्वं ऋषिवर्यः स्निह्यति यस्तव पुत्रे मुह्यति सनमायिकैः पुनः शोकैः द्रुह्यति यस्य तु नश्येत् इत्यवदक्ते महत्त्वं ऋषिवर्यः स्निह्यति यस्तव पुत्रे मुह्यति सनमायिकैः पुनः शोकैः द्रुह्यति यस्य तु नश्येत् इत्यवदक्ते महत्त्वं ऋषिवर्यः